सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते
सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं
सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं
सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा
सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते
सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजय यागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्र
गुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुलिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं
तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं
तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं
तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं
शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्प सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमेजययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं
वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे जययागान्ते आस्तिकवचनम् अनन्ताय नमस्तुभ्यं सहस्रशिरस्ते नमः नमोऽस्तु पद्मनाभाय नागानां पतये नमः अनन्तो वासुकिं शेषं तक्षकगुळिकस्तथा सर्पभद्रान्ते दूरं गच्छ महावेशम् जनमे